गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजतिभ्यो नमः। श्रीमते रामानुजाय नमः। श्री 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 परमसवित पापय गुरुभ्यो नमः। श्री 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 चैतन्य श्रीमन्नारायण रामानुजन जीव स्वामी गुरुभ्यो नमः। ओम नमो वेंकटेशाय। తూముకుంట స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో ప్రతిరోజు వేద పఠనంలో భాగంగా ఈరోజు వేద పఠనం. హరి ఓం. ఆన ఇంద్రో దురాదానాసాదవిష్టీకృతవసేయాస దుగ్రహా ओजिष्टेभिर्नवतिर्वज्रबाहो संगे समुत्सुतुर्वनी पृतन्योन् आन इन्द्रो हरिभिर्यात्वच्चार्वाचीनो वसेरादसे च तिष्ठातिवज्रीमघवाविरक्षीमम् यज्ञमनुनो वाजसातौ इमं यज्ञं त्वमस्माकमिन्द्रपुरोदद शनिष्यसि क्रतुं नः श्वग्नीपवज्रिन्सनये धनानां त्वया वयमर्य आजिञ्जयेम उषन्नुषुनः सुमना उपागे सोमस्य नु शुशुतस्य स्वधावः पा इन्द्रप्रतिव्युतस्य मध्वः समन्दसाममदः वृश्चेनाः वियोररप्सु ऋषिभिर्नवेभिर्वृक्षो न पक्वः शून्यो न जेता मर्यो न योषामभीमस्य मानोच्चारिवग्निपुरोहतमिन्द्रम्. ॐ शान्ति शान्ति शान्तिः. सहना भवतु सहना भुनक्तु सह वीर्यङ्करवावहै तेजस्विनामवतीतमस्तु मा विद्विषावहै. ॐ शान्ति शान्ति शान्तिः.